एकाशीतितमस्सर्गः सभास्थानम् ततो नन्दीमुखीं रात्रिं भरतं सूतमागधाः तुष्टुवुर्वाग्विशेषज्ञाः स्थवैर्मङ्गलसंहितैः सुवर्णकोणाभिहतक प्राणदध्यामदुन्दुभिः दद्मुशङ्खाश्च शतशः वाद्यांश्चोच्चावचस्वरान् सतूर्यघोषस्सुमहान् दिवमापूरयन्निव भरतं शोकसन्तप्तं भूयशोकैररन्ध्रयते ततः प्रबुद्धो भरतः तं घोषं सन्निवर्त्य च नाहं राजेति चाप्युक्त्वा शत्रुघ्नमिदमब्रवीत् पश्य शत्रुघ्नकैकेय्या लोकस्यापकृतं महत् विसृज्य मयि दुःखानि राजा दशरथो गतः तस्यैषा धर्मराजस्य धर्ममूला महात्मनः परिभ्रमति राजश्रीः नौरिवाकर्णिकाजले यो हि नः सुमहान्नाथक सोऽपि प्रव्राजितो वनम् अनया धर्ममुत्सृज्य मात्रा मे राघव स्वयम् इत्येवं भरतं प्रेक्ष्य विलपन्तं विचेतनम् कृपणं रुरुधुः सर्वाः सस्वरं योषितस्तदा तथा तस्मिन् विलपति वसिष्ठो राजधर्मवित् सभामिक्ष्वाकुनाथस्य प्रविवेश महायशाः शातकुम्भमयीं रम्यां मणिरत्नसमाकुलां सुधर्मामिव धर्मात्मा सगण प्रत्यपद्यत सकाञ्चनमयं पीठं परार्ध्यास्तरणावृतम् अध्यास्त सर्ववेदज्ञः दूताननुशशास च ब्राह्मणान् क्षत्रियान् वैश्यान् अमात्यान् गणवल्लभान् क्षिप्रमानयता व्यग्राः कृत्यमात्यैकं हिनक स राजपुत्रं शत्रुघ्नं भरतं च यशस्विनं युधाजितं सुमन्त्रं च ये च तत्र हिता जनाः ततो हलहला शब्दग सुमहान् समपद्यत रथैरश्वैर्गजैश्चापि जनानामुपगच्छताम् ततो भरतमायान्तं शतक्रतुमिवामराः प्रत्यनन्दन् प्रकृतयग यथा दशरथं तथा ह्रद इव तिमिनागसंवृतक स्तिमितजलो मणिशङ्ख शर्करः दशरथसुतशोभिता सभा सदशरथेव बभौ यथा पुरा इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे सभास्थानं नाम एकाशीतितमः सर्गः।